ज्ञानानां त्वा गणपतिगुं भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन् नूतिपि सीदसादनम् गणानां त्वा त्वा गणानां गणानां त्वा गणपतिं गणपतिं त्वा गणानां गणानां त्वा गणपतिं त्वा गणपतिं गणपतिं त्वा त्वा गणपतिगुं हवामहे हवामहे गणपतिं त्वा त्वा गणपतिगुं हवामहे गणपतिगुं हवामहे हवामहे गणपतिं गणपतिगुं हवामहे कविं कविगुं हवामहे गणपतिं गणपतिगुं हवामहे कविं गणपतिमिति गणपतिं हवामहे कविं कविगुं हवामहे हवामहे कविं कवीनां कवीनां कविगुं हवामहे हवामहे कविं कवीनां कविं कवीनां कवीनां कविं कविं कवीनामुपमश्रवस्तमम् उपमश्रवस्तमन् कवीनां कविं कविं कवीनामुपमश्रवस्तमम् कवीनामुपमश्रवस्तममुपमश्रवस्तमम् कवीनां कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणां ज्येष्ठराजं ज्येष्ठराजं ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां ज्येष्ठराजं ज्येष्ठराजं ब्रह्मणां ब्रह्मणः ज्येष्ठराजमिति ज्येष्ठराजम् ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पते ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणस्पत आपते ब्रह्मणो ब्रह्मणस्पत आ पत आपते पत आनो न आपते पत आनः आनो न आन शृण्वन् शृण्वन्न आन शृण्वन् न शृण्वन् शृण्वन्नो न शृण्वन्नूतिपि रूतिभिः शृण्वन्नो न शृण्वन्नूतिभिः शृण्वन्नूतिपि रूतिभिः शृण्वन् शृण्वन्नूतिभिः सीद सीदोदिभिः शृण्वन् शृण्वन्नूतिभिः सीद ऊतिभिः सीद सीदोदिभि रूतिभिः सीद साधनगुं साधनगुं सीदोदिभि रूतिभिः सीद साधनम् ऊतिभिरित्युदिभिः सीद साधनगुं साधनगुं सीद सीद साधनम् साधनमिति साधनम् ॐ शान्ति शान्ति शान्तिः।